श्री राम जय जय राम, श्री राम जय जय राम। नारायण समारंभां शंकराचार्य मध्यमां अस्मदाचार्य पर्यन्तां वन्दे गुरुपरम्पराम्। श्री गुरुचरण सरोज रज निज मन मुकुर सुधार, बरनो रघुबर विमल जसु जो दायक फलचार। ओम श्री सीतारामचंद्राभ्यां नमः, उमा महेश्वराभ्यां नमः, ओम श्री एकादश की शेश्वरधाम सरकार श्रीमते नमः। ओम श्री परमात्मे नमः। श्रीमद्भगवद्गीता षष्ठोऽध्यायः। श्री भगवानुवाच अनाश्रितः कर्मफलं कार्यं कर्म करोति यः स सन्न्यासी च योगी च न निरग्निर्न चाक्रियः। यं सन्न्यासमिति प्राहुर्योगं तं विद्धि पाण्डव, न ह्यसन्न्यस्तसंकल्पो योगी भवति कश्चन। आरुरुक्षोर्मुनेर्योगं कर्म कारणमुच्यते, योगारूढस्य तस्यैव समः कारणमुच्यते। यदा हि नैन्द्रियार्थेषु न कर्मस्वनुसज्जते, सर्वसंकल्पसन्न्यासी योगारूढस्तदोच्यते। उद्धरेदात्मनात्मानं नात्मानमवसादयेत्, आत्मैह्यात्मनो बन्धुरात्मैव रिपुरात्मनः। बन्धुरात्मनस्तस्य येनात्मैवात्मना जितः, अनात्मनस्तु शत्रुत्वे वर्तेतात्मैव शत्रुवत्। जितात्मनः प्रशान्तस्य परमात्मा समाहितः, शीतोष्णसुखदुःखेषु तथा मानापमानयोः। ज्ञानविज्ञानतृप्तात्मा कूटस्थो विजितेन्द्रियः, युक्तो इत्युच्यते योगी समलोष्टास्मकाञ्चनः। सुहृन्मित्रायुरुदासीन मध्यस्थद्वेष्य बन्धुषु, साधुष्वपि च पापेषु सम्बुद्धिर्विशिष्यते। योगी युञ्जीत सततमात्मानं रहस्य स्थितः, एकाकी यच्चित्तात्मा निराशीरपरिग्रह। शुचो देशे प्रतिष्ठाप्ये स्थिरमासनमात्मनः, नात्रुच्छित्तं नातिनीचं चैलाजिनकुशोत्तरम्। तत्रैकाग्रं मनः कृत्वा यच्चित्तेन्द्रियक्रियः, उपविश्यासने युञ्ज्याद्योगमात्मविशुद्धये। समं कायशिरोग्रीवं धारयन्नचलं स्थिरः, सम्प्रेक्ष्य नासिकाग्रं स्वं दिशश्चानवलोकयन्। प्रशान्तात्मा विगतभिर्ब्रह्मचारी व्रते स्थितः, मनः संयममच्चित्तो युक्त आसीत् मत्परः। युञ्जन्नेवां सदात्मानं योगी नियतमानसः, शान्तिं निर्वाणपरमां मत्संस्थामधिगच्छति। नाश्नत्यश्नस्तत्सु योगोऽस्ति, न चैकान्तमनस्नता, न चाति स्वप्नशीलस्य जाग्रतो नैव चार्जुन। युक्ताहारविहारस्य युक्तचेष्टस्य कर्मसु, युक्तस्वप्नावबोधस्य योगो भवति दुःखः। यदा विनयतं चित्तम् आत्मन्येवावतिष्ठते, निःस्पृहा सर्वकामेभ्यो युक्त इत्युच्यते। तदा यथा दीपो निवातस्थो नेङ्क्ते सोपमा स्मृता, योगिनो यच्चित्तस्य युञ्जतो योगमात्मनः। यत्रोपरमते चित्तं निरुद्धं योगसेवया, यत्र चैवात्मनात्मानं पश्यन्नात्मनि तुष्यति। सुखमात्यन्तिकं यत्तद्बुद्धिर्ग्राह्यमतीन्द्रियं, वेत्ति यत्र न चैवाग्रं चैवायं स्थितश्चलति तत्त्वतः। यं लब्धा चापरं लाभं मन्यते नाधिकं ततः, यस्मिन् स्थितो न दुःखेन गुरुणापि विचाल्यते। तं विद्यात् दुःखसंयोग वियोगं योगिसंज्ञितं, स निश्चयेन योक्तव्यो योगो अनिर्विष्णचेतसा। संकल्पप्रभवान् कामांस् त्यक्त्वा सर्वान् शेषतः, मनसैवेन्द्रियग्रामं विनियम्य समन्ततः। शनैरुपरमेतद्बुद्ध्या धृतिगृहीतया, आत्मसंस्थं मनः कृत्वा न किञ्चिदपि चिन्तयेत्। यतो निश्चरति मनश्चञ्चलमिस्थिरं, ततस्ततो नियम्य तदात्मन्येव वशं नयेत्।
प्रशान्तमनसं ह्येनं योगिनं सुखमुत्तमम् उपैति शान्तरजसं ब्रह्मभूतमकल्मषं युञ्जन्नेवं सदात्मानं योगी विगतकल्मषः सुखेन ब्रह्मसंस्पर्शमत्यन्तं सुखमश्नुते सर्वभूतस्थमात्मानं सर्वभूतानि चात्मनि ईक्षते योगियुक्तात्मा सर्वत्र समदर्शनः यो मां पश्यति सर्वत्र सर्वं चामयि पश्यति तस्याहं न प्रणश्यामि स च मे न प्रणश्यति सर्वभूतस्थितं यो मां भजत्येके त्वमाश्रितः सर्वथा वर्तमानोऽपि स योगी मयि वर्तते आत्मौपन्नेन सर्वत्र समं पश्यति यो अर्जुन सुखं वा यदि वा दुःखं स योगी परमो मतः। अर्जुन उवाच यो अयं योगस्त्वया प्रोक्तः साम्येन मधुसूदन एतस्याहं न पश्यामि चञ्चलत्वस्थितिं स्थिरं चञ्चलं हि मना कृष्णे प्रमाथि बलवदृढं तस्याहं निग्रहं मन्ये वायोरिव दुष्करं। श्रीभगवानुवाच असंशयं महाबाहो मनोन्दुर्निग्रहं चलम् अभ्यासेन तु कौन्तेय वैराग्येण च गृह्यते असंयतात्मना योगो दुष्प्राप्य इति मे मतिः वस्यात्मना तु यत्ता शक्यो अवाप्तुमुपायतः। अर्जुन उवाच अयति श्रद्धयोपेतो योगाश्चलितमानसः अप्राप्य योगी संसिद्धिं काम गतिं कृष्ण गच्छति कश्चिन्नो भवय विभ्रष्ट छिन्ना भ्रमयो नश्यति अप्रतिष्ठो महाबाहो विमूढ़ो ब्रह्मणः पथि एतन्मे संशयं कृष्ण छेत्तुर्मर्हस्य शेषतः त्वदन्या संशयस्यास्य छेत्ता नायुपद्यते। श्री भगवान उवाच पार्थ नैवेहि नामुत्रो विनाशस्तस्य विद्यते न हि कल्याणकृत् कश्चित् दुर्गतिं तात गच्छति प्राप्य पुण्यकृतां लोकानुषित्वा शाश्वती समाः शुचीनां श्रीमतां गेहि योगभ्रष्टोऽभिजायते अथवा योगिनामेवे कुले भवति धीमताम् एतद्धि दुर्लभतरं लोके जन्म यदीदृशं तत्र तं बुद्धिसंयोगं लभते पौर्वदेहिकं यत्ते चातनो भूया संसिद्धौ कुरु नन्दन पूर्वाभ्यासेन तेनैवे ह्रियते ह्यवसोऽपि सः जिज्ञासुरवयोगस्य शब्दब्रह्माति वर्तते प्रयत्नाद्यतमानस्तु योगी संशुद्ध किल्बिषः अनेक जन्म संसिद्धस्ततो याति परांगतिम् तपस्विभ्यो अधिको योगी ज्ञानिभ्यो मतोऽधिकः कर्मिभ्यश्चाधिको योगी तस्माद्योगी भवार्जुन योगिनामपि सर्वेषां मद्गतीनान्तरात्मना श्रद्धावान् भजते यो मां समे युक्ततमो मतः। ओम तत्सदिति श्रीमद्भगवद्गीतासु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे आत्मसंयोगो नाम षष्ठोऽध्यायः। श्रीराम जय जय राम श्रीराम जय